ദശകം 94 തത്വജ്ഞാനോൽപത്തി. ശുദ്ധാ നിഷ്കാമധർമ്മൈ പ്രവര ഗുരുഗിരാ തത്സ്വരൂപം പരം തേ ശുദ്ധം ദേഹേന്ദ്രിയാദിവ്യപഗതമഖില വ്യാപ്തമാവേദയന്തേ നാനാത്വസ്ഥൗല്യകാർഷ്യാദിതു ഗുണജവപുംസംഗദോധ്യാസിതം തേ വഹ്നേർദാരുപ്രഭേദേഷു ഇവ മഹദണുദാദീപ്തദാശാന്തതാദീ ആചാര്യാഖ്യ അധരസ്ഥാരണി സമനുമിലചിഷ്യ രൂപോത്തരാര അന്യാവേധോഭാസിതേന സ്ഫുടതര പരിബോധാഗ്നിനാ ദഹ്യമാനേ കർമാലീവാസനാ തത്കൃതതനുഭുവന ഭ്രാന്തി കാന്താരപൂരേ ദാഹ്യാഭാവേന വിദ്യാശിഖിനി ച വിരദേ ത്വന്മയീ ഖല്വവസ്ഥാ. ഏവം ത്വത്പ്രാപ്തിദോന്യോ നഖി ഖലു നിഖിലക്ലേശഹാനേരുപായഃ നൈകാന്താത്യന്തികാസ്തേ കൃഷിവദഗത ഷാഡ്ഗുണ്യ ഷട്കർമ്മയോഗാः ദുർവൈകല്യൈരകല്യാ അപി നിഗമപദാ തത്ഫലാന്യപ്യവാപ്താः മത്താസ്ത്വാം വിസ്മരന്ത പ്രസജതി വദനെ യാന്തൃനന്ദാൻ വിഷാദാൻ त्वल्लोकादन्यलोकक्वनु यत्परार्धं त्वयान्दे त्वद्भीतसत्यलोकेऽपि न सुखवसति पद्मभूपद्मनाभ। एवं भावे त्वधर्मार्जित बहुतमसां का कथा नारगाणां वरद कृपणबन्धो कृपापुरसिन्धो। याथार्थ्या त्वन्मयस्यैव हि मम न विभो वस्तुतो बन्धमोक्षौ माया विद्यातनुभ्यां तव तु विरचितौ स्वप्नबोधोपमौ तौ वन्दे जीवद्विमुक्तं गतवति च विधा तावदी तावदेको भुङ्क्ते देहद्रुमस्थो विषयफलसा नापरो निर्व्यथात्मा जीवन्मुक्त्वत्वमेवं विधिमिति वचसा किं फलं दूरदूरे तन्नामाशुद्धबुद्धेन च खलु मनसः शोधनं भक्तिनोत्यत् तन्मे विष्णो कृषीष्टा त्वयि कृतसकल प्रापणं भक्तिभारम् येन स्यामंशु किञ्चित् गुरुवचनमिलत्वत्प्रबोधस्त्वदात्मा शब्दब्रह्मण्यपीकप्रयतितमनस त्वां न जानन्ति केचित् कष्टं वन्द्यश्रमास्ते चिरतरमिकगां बिभ्रदे निष्प्रसूतिम् यस्यां विश्वाभिरामा सकलमलकरा दिव्यलीलावताराः सज्जित् च रूपं तव न निगदितं तां न वाचं भृमासम् यो यावन्त्यादृशो वा त्वमिति किमपि नैवावगच्छामि भूमन् एवं चानन्यभावा त्वदनुभजनमेवाद्रिये चैद्यवैरिन् त्वल्लिङ्गानां त्वदङ्घ्रि प्रियजनसदसां दर्शनस्पर्शनादिः भूयान् मे त्वत्प्रभूजानदिनुदि गुणकर्मानुकीर्त्यादरोऽपि यद्यद्दुर्लभ्येदत्तत्त तव तं समुपहृतं देवदासोऽस्मि तेऽहं त्वद्गेहोन्मार्जनाद्यं भवतु मम कर्मायमेव सूर्याग्नि ब्राह्मणात्मादिषु लसित चतुर्बाहुमाराधये त्वाम् त्वत्प्रेमार्द्रत्वरूपो मम सततमभिष्यन्दतां भक्तियोगः ऐक्यं ते दानहोमव्रतनियमतपः साङ्ख्ययोगैर्दुरापम् त्वत्साङ्गेनैव गोप्यः किल सुहृदितमा प्रापुरानन्दसान्द्रम् भक्तेष्वन्येषु भूयस्वपि बहुमनुषे भक्तिमेव त्वमासां तन्मे त्वद्भक्तिमेव द्रढय हरगदान् कृष्णवादालयेशा। सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द। नारायण अखिल गुरु भगवन् नमस्ते।